श्री गुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 47 to 50। 47 अभिधा कृतिर् भिदा कृतिः अचिदा कृतिरपि चिदा कृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्। 48 शिव शिव पश्यन्ति समं श्री कामाक्षि कटाक्षिताः पुरुषाः विपिनं भवनम् अमित्रं मित्रं लोष्टं च युवति बिम्बोष्ठम्। 49 कामपरिपन्ति कामिनी कामेश्वरी कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी। 50 मध्ये हृदयं मध्ये निखिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्र कार्मुख चन्द्रसमाभां नमामि कामाक्षीम्। अभिधा कृतिर्भिधा कृतिः अचिदा कृतिरपि चिदा कृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्। शिव शिव पश्यन्ति समं श्रीकामाक्षि कटाक्षिताः पुरुषाः विपिनं भवनम् अमित्रं मित्रं लोष्टं च युवति बिम्बोष्ठम्। कामपरिपन्ति कामिनी कामेश्वरी कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी। मध्ये हृदयं मध्ये निखिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुख चन्द्रसमाभां नमामि कामाक्षीम्।